गजाननं भूतगणादिसेवितं कपित्तजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। पञ्चाननतनुर्भूतान् पञ्चाक्षरमनुपमान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यं जगद्गुरुन्। जियात् श्रीरेणुकाचार्यः शिवाचार्यशिखामणिः यो वीरशैवसिद्धान्तं स्थापयमास भूतले विश्वेशलिङ्गसम्भूतं विश्वविद्याविबोधकं विश्ववन्द्यं सदा वन्दे विश्वाराध्यं जगद्गुरुम्। ಉಳ್ಳವರು ಶಿವಾಲಯ ಮಾಡುವರಯ್ಯ ನಾನೇನ ಮಾಡಲಿ ಬಡವನಯ್ಯ ಎನ್ನ ಕಾಲೇ ಕಂಬ ದೇಹವೇ ದೇಗುಲ ಸ್ವರವೇ ಹೊನ್ನ ಕಳಸವಯ್ಯ ಕೂಡಲ ಸಂಗಮ ದೇವ ಸ್ಥಾವರ ಕಳಿವುಂಟು ಜಂಗಮ ಕಳಿವಿಲ್ಲ ಸ್ಥಾವರ ಕಳಿವುಂಟು ಜಂಗಮ ಕಳಿವಿಲ್ಲ ಸರ್ವಮಂಗಳ ಮಾಂಗಲ್ಯೆ ಶಿವೆ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣ್ಯೆ ತ್ರಯಂಬಕೆ ಗೌರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ। ಶ್ರೀ ಗಣೇಶ ಶಾರದಾ ಗುರುಭ್ಯೋ ನಮಃ। ಅಥ ಶ್ರೀ ರುದ್ರಾಧ್ಯಾಯೇನ ಮಹಾಭಿಷೇಕಃ। ಹರಃ ಓಂ। ಅಸ್ಯ ಶ್ರೀ ರುದ್ರಸ್ಯ ಪ್ರಶ್ನಸ್ಯ ಅನುಷ್ಠುಪ್ ಚಂದ್ರಃ ಅಘೋರ ಋಷಿಃ ಸಂಕರ್ಷಣ ಮೂರ್ತಿ ಸ್ವರೂಪೋ यो सावादित्यः परमपुरुषस्य एष रुद्रो देवता अग्निक्रतुचरमायामिष्टि कायागं शतरुद्रीय जपाभिषेकयोर्विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो वृष्टुभस्तिस्रः पङ्कय सप्तानुष्टुभो द्वे जगत्यौ श्रीपरमेष्टि ऋषिः श्रीपरमेश्वर प्रीत्यर्थे शतरुद्रीय जपेऽभिषेके च विनियोगः। अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः
सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसि स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरूढपशुबन्धात्मने कवचाय ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। सर्वकृत्वात्मने अस्नाय फट्। ॐ भूर्भुवस्सुरोमिति दिग्बन्धः। ध्यानम् आपाताळनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुर। ज्योतिस्फाटिकलिङ्गमौळि विलसत्पूर्णेन्दुवान्तामृतैः। अस्तोकाप्लुतमेकवारमनिशं रुद्रानुवाकाञ्जपन्। ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः। कण्ठे कालाकपर्दा कलितशशी कलाश्चण्डकोदण्डहस्ताः। त्रक्षा रुद्राक्षा भूषा सुललितविभवा शाम्भवा मूर्तिभेदा। रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम्। शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम्। शुद्धं पूर्णचिदानन्दं सदा शिवमहं भजे। हरः ॐ। नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यातयिषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्याया तव तयानो रुद्रं मृडय। या ते रुद्रशिवा तनु रघोरा पापकाशिनी। तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरित्रतां कुरु माहीगंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चा वदामसि। यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असत। अद्य वोचदधिवक्ता दैवोऽपिशक। अहिङ्गश्च सर्वान् जम्बयन् सर्वाश्च यातु नान्यः। असौ यस्ताम्रो अरुणवुत बभ्रुः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु। श्रीता सहस्रशो वैशाखम् ईडयेमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन् उदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः।
धनस्व मुभयोरात्नियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वप तत्यदन्मस्वगम् सहस्राक्षशतेषु धे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विज्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत अनेशन्यशेषव आभुरस्य निशङ्गतिः याते हेतिर्मिडुष्टमा हस्ते बभूव ते धनुः तयास्मान् विश्वतस्ममयक्ष्मय परिभुज नमस्ते अश्वायुधाय नातताय तृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिर्रस्मान् ऋणक्तु विश्वतः अथो य इषुदिस्तवारे अस्मन्निहेलितम् ॐ शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हर ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे कृतुश्च मे कृतिश्च मे सरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सुश्च मे चित्तं च मे आदितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे इति प्रथमोऽनुवाकः। हर ॐ नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्लुष्याय निव्याधिने अन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविदे क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वारिवाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता यौषधीनां पतये
पतये नमो नमो कृष्णवीताय धावते सत्त्वानां पतये नमः ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्रिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपदं च वृद्धं च मे वृद्धिश्च मे कृप्तं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे इति द्वितीयोऽनुवाकः हरः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो ककुवाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्च्यते परिवञ्च्यते साधूनां पतये नमो नमो निचेरवे परिचराणां पतये नमो नमस्तुकाविभ्यो जिगागंसद्भ्यो मुष्णतां पतये नमो नमो असिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नमः इषिमद्भ्यो धन्वानिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयुश्चभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्मद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सौपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः शं च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च ऋतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे इति तृतीयोऽनुवाकः हरः नमः आव्याधिनीभ्यो विविदन्तिभ्यश्च वो नमो नमः उगणाभ्यस्तकं हतिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो
नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमो सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षुद्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो दन्मकृद्भ्यश्च वो नमो नमो मृगैभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्निश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च मा औदित्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे पूवयाश्च मे अन्नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अण्वश्च मे श्यामाकाश्च मे निवाराश्च मे इति चतुर्थोऽनुवाकः हरः ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्ष्यसे च नमो रुद्राय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वसन्याय च नमः स्रोतस्याय च द्वीप्याय च अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे वीरुदश्च मे औषधयश्च मे कृष्टपच्चं च मे अकृष्टपच्चं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च हेमश्च मे इतिश्च मे गतिश्च मे इति पञ्चमोऽनुवाकः नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च
नमो मध्यमाय च पगल्वाय च नमो जगन्याय च बुद्धियाय च नमः सोव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः ऊर्वर्याय च कल्याय च नमः श्लोक्याय च वसन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः शुषेणाय च शुरताय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे उषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे इति षष्ठोऽनुवाकः। हरः ॐ नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रनुषाय च नमो धूताय च प्रयुताय च नमो निषङ्गिणे च इषुधिमते च नमः श्रीक्ष्णेशवे चायुधीने च नमः स्वायुधाय च सुधन्वने च नमः सूर्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरसाय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च पत्याय च नमो वाक्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च अगुंशुश्च मे रश्मिश्च मे अधाभ्यश्च मे अधिपतिश्च मे उपागंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्राहश्च मे अधिग्राहश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदियाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीव्रतश्च मे हार्योजनश्च मे इति सप्तमोऽनुवाकः। हरः ॐ नमः सोमाय च रुद्राय च नमस्ताराय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च
नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः सेत्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतर्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाहाय च इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिश्नियाश्च मे सृषश्च मे संसाश्च मे स्रावाश्च मे स्वरवश्च मे उपरवाश्च मे अधिशवणे च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतभृच्च मे आदवनीयश्च मे अग्नीन्द्रश्च मे हविर्दानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अवभृतश्च मे स्वगाकारश्च मे न्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः इति अष्टमोऽनुवाकः हरः ॐ नमः हिरण्याय च प्रथमाय च नमः किंशिलाय च क्षयाय च नमः कपर्दिने च पुलस्तये च नमः घोषाय च द्रव्याय च नमः स्थल्याय च गेह्याय च नमः पाट्याय च गौहरेशाय च नमो हृदयाय च निविष्टाय च नमः पावं सव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशद्याय च नमो पकुर्माणाय च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमः वकिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षिणकेभ्यो देवानागं हृदयेभ्यो नमः विचित्मनकेभ्यो देवानागं हृदयेभ्यो नमः अनिर्हतेभ्यो देवानागं हृदयेभ्यो नमः अमिवक्येभ्यः देवानागं हृदयेभ्यः अग्निश्च मे गर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथ्वी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे षट्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ताम् वृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्रन्तरे च मे यज्ञेन कल्पेताम् इति नमोऽनुवाकः हरः ॐ द्रापे
अंधसस्पते दरिद्रनीललोहिता येषां पुरुषाणां मेषां पशूनां माभेर्मारो मोहेषां किञ्चनाममत याते रुद्रशिवातनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभारामहिमतिं यथा नश्वमस्वविपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रतनुमयस्कृधि क्षयद्वीराय नमसा विधेमते यच्चञ्च योश्चमयूराय निजे पिता तदश्यामा तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षितं मान उक्षितं मानो वधि पितरं मोतमातरं प्रियामानस्तनुवः रुद्ररीरिषः मानस्तोके तनये मान आयुषी मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधिर्हस्मन्तो नमसा विधेमते आरात्रिकोऽग्न उत पूरुषज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देवा बृह्यदाच न शर्म यच्चद्विबर्हाः स्तुहि श्रुतं गत्तसदं यवानां मृगं न भीममुपहत्तुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्रुणक्तु परिद्वेषस्य दुर्मतिरागायोः अवस्थिरामगवद्भ्यस्तनुष्व मीढस्तूकाय तनयाय मृडय मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्रिं ससान आचर पिनाकं बिभ्रदागहि विकिरद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति गर्भाश्च मे वत्साश्च मे द्रविश्च मे त्रयीश्च मे द्वितीयवाच्च मे द्वितीयौही च मे पञ्चाचश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे षष्ठवाश्च मे षष्ठौही च म वृक्षा च मे वशा च म वृषभश्च मे विलिहश्च मे अनड्वाश्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम्
दशमो नुवाकः हरः ॐ सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां शेषागं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा शर्वा अध क्षमाचराः नीलग्रीवा शितिकण्ठा दिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षय ऐलवृधायुधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयाहंसश्च दिशो रुद्रावितस्मिरे तेषागं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचिर्दश दक्षिणादश प्रतीचिर्दशो दीचिर्दशो द्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं दीष्मो यश्च नो द्वेष्टितं भोजम्बे दधामि एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मा एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मा एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मा एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च बीजश्च ऋतश्च सुवश्च मूर्धा च वैष्ण्याश्चान्तायनाश्चान्तश्च भुवनश्च भुवनश्वाधिपतिश्च इति एकादशानुवाकः इडादेवूर्वमनुर्यज्ञ ये बृहस्पति रुक्तामदानि शङ्कसि षड्विश्वे देवा सूक्तवाचः पृथिवी मातर्मा माहि गंसिल् मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासहं शुश्रषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु